नमः सोमाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय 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 च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च रुद्राय च नमः नमो नमश्च नमः साम्राय ताम्राय नमश्च नमः साम्राय नमस्ताम्राय ताम्राय नमो नमस्ताम्राय च ताम्राय नमो नमस्ताम्राय च ताम्राय च ताम्राय ताम्राय च ताम्राय च ताम्राय ताम्राय चारुणाय चारुणाय अरुणाय च चारुणाय च चारुणाय च चारुणाय च अरुणाय च चारुणाय अरुणाय च नमो नमश्चारुणाय अरुणाय च नमः च नमो नमश्च नमः शङ्गाय शङ्गाय नमश्च नमः शङ्गाय नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय च शङ्गाय नमो नमः शङ्गाय च शङ्गाय च शङ्गाय शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय च पशुपतये च पशुपतये पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतयेति पशुपतये च नमो नमश्च नमः उग्राय उग्राय नमश्च नमः उग्राय नमः उग्राय उग्राय नमो नमः उग्राय च उग्राय नमो नमः उग्राय च उग्राय च उग्राय उग्राय च भीमाय भीमाय उग्राय उग्राय च भीमाय च भीमाय भीमाय च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमश्च भीमाय भीमाय च नमः च नमो नमः च नमो अग्रे वदाय अग्रे वदाय नमः च नमो अग्रे वदाय नमो अग्रे वदाय अग्रे वदाय नमो नमो अग्रे वदाय च अग्रे वदाय नमो नमो अग्रे वदाय च अग्रे वदाय च अग्रे वदाय अग्रे वदाय च दूरे वदाय चाग्रे वदाय अग्रे वदाय च दूरे वदाय अग्रे वदायेत्यग्रे वदाय च दूरे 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 वदाय च नमो नमः च दूरे वदाय नमः दूरे वदायेति दूरे वदाय च नमो नमः च नमो हंसे हंसे च हनीयसे हनीयसे च हंसे हंसे च हनीयसे च हनीयसे हनीयसे च हनीयसे च हनीयसे च हनीयसे च हनीयसे च हनीयसे हनीयसे च नमो नमः च हनीयसे हनीयसे च नमः च नमो नमः च नमो वृक्षेभ्यो वृक्षेभ्यो नमः च नमो वृक्षेभ्यः नमो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यः वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमो नमो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्यो नमो नमो हरिकेशेभ्यो नमस्ताराय ताराय नमो हरिकेशेभ्यो नमस्ताराय हरिकेशेभ्य इति हरिः केशेभ्यः नमस्ताराय ताराय नमो नमस्ताराय नमो नमस्ताराय नमो नमस्ताराय नमः
ताराय नमो नमस्ताराय ताराय नमः शम्भवे शम्भवे च नमस्ताराय ताराय नमः शम्भवे नमः शम्भवे शम्भवे नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे शम्भवे च मयो भवे च शम्भवे शम्भवे च मयो भवे शम्भव इति शम्भवे तमयो भवे तमयो भवेत तमयो भवेत तमयो भवेत मयो भवेत तमयो भवे मयो भवे च नमो नमश्च मयो भवे च नमः मयो भवे इति मया भवे च नमो नमश्च च नमः शङ्कराय शङ्कराय नमश्च च नमः शङ्कराय नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय च शङ्कराय च मयस्कराय च शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय तमयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च नमो नमश्च मयस्कराय च नमः मयस्करायेति मयः कराय नमो नमस्ते नमः शिवाय नमस्ते नमः शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय च शिवतराय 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 च नमो नमश्च शिवतराय च नमः शिवतरायेति शिवतराय नमो नमश्च च नमस्तीर्थ्याय नमश्च च नमस्तीर्थ्याय नमो नमस्तीर्थ्याय च तीर्थ्याय नमो नमस्तीर्थ्याय च नागस्टे तीत्याय च तीत्याय च कूल्याय च तीत्याय च कूल्याय च कूल्याय च कूल्याय च कूल्याय च नमो नमः च कूल्याय च नमः च नमो नमः च नमः पाद्याय नमः च नमः पाद्याय नमो नमः पाद्याय च पाद्याय नमो नमः पाद्याय च पाद्याय च पाद्याय च वाद्याय च पाद्याय च वाद्याय च वाद्याय वाद्याय च वाद्याय च वाद्याय च वाद्याय च अवाद्याय च वाद्याय च नमो नमः च वाद्याय च नमः च नमो नमः च नमः प्रतरणाय नमः च नमः प्रतरणाय नमो नमः प्रतरणाय च प्रतरणाय नमो नमः प्रतरणाय च प्रतरणाय च प्रतरणाय च तरणाय योत्तरणाय च प्रतरणाय चोत्तरणाय तरणायेति प्रतरणाय चोत्तरणायोत्तरणाय चोत्तरणाय च चोत्तरणाय च उत्तरणाय च चोत्तरणाय योत्तरणाय च नमो नमः चो नमः चोत्तरणाय योत्तरणाय च नमः उत्तरणाय योत्तरणाय च नमो नमः च नमः आताद्याय नमः च नमः आताद्याय नमः ताद्याय नमो नमः आताद्याय च ताद्याय नमो नमः ताद्याय च ताद्याय च ताद्याय च लाद्याय च पद्याय च लाद्याय अताय येत्याय तद्याय च लाद्याय च लाद्याय च अलाद्याय च लाद्याय च नमो नमः च लाद्याय च नमः अलाद्यायेत्या लाद्याय च नमो नमः च नमः षष्ट्याय नमः च नमः षष्ट्याय சொல்லுங்க கண்ணே அனிருத் மாமா எனக்கு இப்ப நான் ருத்ரகணம் இப்ப வரைக்கும் படிக்கல மாமா 217 சரி ரைட் ஓகே
அதுக்கடுத்து குழந்தை நீ யாரா? முகுந்தன். அவன் சொல்லட்டும். வேதாந்த். உபநிஷத் சொல்ல கண்ணே. மகாநாயகன் உபநிஷத்தை எடுத்துக்கோ. மகாநாயகன் உபநிஷத் தானே சொல்லிட்டு இருக்கேன். சீச்சாவல்லி முடிச்சிட்டியா? என்ன மாமா? சீச்சாவல்லி பிருகுவல்லி முடிச்சிட்டியோன்றா? அது சொல்றா. ஏதாவது ஒன்று எடுத்து சொல்லு.